श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतु भगवान ब्रह्मा देवता। ओम बीजं रश्मिमतिरिति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनजः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च
फलं चैवाग्निहोत्राणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयात्मयामं तं कश्चित् वेदरूपप्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्तप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यानपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं
मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तिं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वला भवे नित्यं पूजेष्टफलदायिनी मध्यप्रियामृतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलियुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्याव्रविद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रूर्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय
शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्याभक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तिषां पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयात्मयामं तं कश्चित् वेदरूप प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यानपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं
यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तीं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वला भवे नित्यं पूजेष्टफलदायिनी मध्यप्रियां व्रतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलियुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनजः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये
दीनाधिपतये नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमोग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचंडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतं तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रणाम्। वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि। एवमुक्ता तदागस्तु जगाम च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कंठं पातु विभावशुः। स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्तासु नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सृक्किणी। उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्ताण्डो गलं पातु तिशाम्पतिः। पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयात्मयामं तं कश्चित् वेदरूपप्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं।
सत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यानपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तीं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वला भवे नित्यं पूजेष्टफलदायिनी मध्यप्रियामृतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलयुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्याव्रविद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी
ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्याभक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु तिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते
अयात्मयामं तं कश्चित् वेदरूपप्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्याह्नपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तीं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वलाभवे नित्यं पूजेष्टफलदायिनी मध्यप्रियां व्रतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलियुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्याव्रविद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण
ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रूर्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्याभक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः
अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयात्मयामं तं कश्चित् वेदरूपप्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्याह्नपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तीं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वला भवे नित्यं पूजेष्टफलदायिनी मध्यप्रियां व्रतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलियुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्याव्रविद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं
पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनजः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविर्वदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्याभक्त्या वालखिल्याद्भिर्वृतं देवासुरैः सदा वन्द्यं
ग्रहेश्य परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं तु पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तासु नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तिशाम्पतिः पादो ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयात्मयामं तं कश्चित् वेदरूप प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षात् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितिस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामि विवर्जितं सत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्याह्नपयामाश प्रथमं सविता स्वयं तेन प्रमथदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीमातङ्गी स्तोत्रम्। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवीं वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां गुञ्जाहारस्तनाढ्यान्तां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्तिं सरावामां परं ज्योतिस्वरूपिणीं स्वयंभूकुसुमप्रीतां ऋतुयोनिनिवासिनीं स्वस्थां स्मरेद्वरदां परं ज्योतिस्वरूपिणीं रजस्वला भवे नित्यं पूजेष्टफलदायिनी मध्यप्रियां व्रतमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चीनां साध्यां बुद्धिप्रदायिनीं असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलियुतां मांसरुधिरप्रियां नानालङ्कारणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपां प्रसन्नधिः शिवरात्रौ व्रते रात्रौ वारणी दिवसेऽपि वा पौर्णमास्याम् अमावास्यां शनिभौमि दिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे।